सर्वेभ्यो नमस्काराः। अद्य 25-द्विसहस्रतमस्य वर्षस्य ईसाई वर्षस्य सेप्टेम्बर् मासस्य 5मः दिनाङ्कः। अद्य मलयाळदिनदर्शिकाप्रकारेण इत्युक्ते कोल्लवर्षम् इति केरळमध्ये वदन्ति। कोल्लवर्षं मध्ये मलयाळदिनदर्शिकाप्रकारेण चिङ्गम् इति मासमस्ति। चिङ्गमासस्य तिरुवोणदिनमेव। सर्वत्र देशविदेशेषु मलयाळीजनाः ये सन्ति ते अद्य एव महाबली इति पूर्वतनकालस्य महाराजस्य आगमन उत्सवः एव इति विश्वासः। एतस्मिन् दिने एव महाविष्णुः वामनावतारं भूत्वा महाबलीं सुतलोकं प्रति प्रस्थितवान्। सामान्यरीत्या जनाः वदन्ति महाबलीं पाताळम् इत्युक्ते नरके एव नरकं प्रति प्रेषितवान् इति। एतादृशं न। तस्मिन् काले भगवान् एव भूमौ आगत्य महाबलीं सुतलोकं प्रति प्रेषितवान्। तदनन्तरं मलयाळीजनाः इति विश्वासं कुर्वन्ति एतस्मिन् दिने इत्युक्ते तिरुवोणदिने, चिङ्गमासे तिरुवोणदिने महाबली आगत्य केरळे तस्य प्रजानां सौख्यं सर्वम् अन्वेषणं कर्तुं वर्षे एकवारम् आगच्छति इति। अतः तस्मिन् दिने अलङ्कारं सर्वं जनाः कुर्वन्ति। गृहे पुष्परङ्गवल्लीं कुर्वन्ति। मध्याह्नसमये विशिष्ट कदलीफलपत्रे सद्या इति विशेषभोजनस्य परिवेषणं कुर्वन्ति। गृहे एव पाकं कृत्वा। अधुना तु जनाः सर्वं भोजनालयात् एव आनयन्ति। किन्तु प्रातःकाले पूर्वतनकाले एतत् सर्वं गृहे एव जनाः कुर्वन्तः सन्ति। इदानीमहं पवई मध्ये, मुम्बै मध्ये पवई हरिओं नगर् मध्ये स्थितः श्री अय्यप्प विष्णुमन्दिरे अस्मि। अत्रापि प्रातःकाले अहम् आगन्तुं न शक्तवान्। इदानीं तु पत्न्या पुत्र्या च सह अहं सायङ्काले 8 आगतवान्। अत्र क्षेत्रं मन्दिरं पूर्णं पुष्पालङ्कृतमेव। अद्य प्रातःकाले तु अहं श्रुतवान् अत्र बहवः भक्ताः आगतवन्तः भगवतः दर्शनं कर्तुं। किन्तु सायङ्काले न्यूनाः एव जनाः। अद्य तु शुक्रवासरः एव, अतः कार्यालयप्रवृत्तिदिनम् इति अपि अहं चिन्तयामि। अतः एव सायङ्काले न्यूनाः जनाः। अत्र पवई मध्ये अस्माकं श्री अय्यप्प विष्णुमन्दिरे मलयाळीजनाः अत्र एकत्रीकरणं कृत्वा बहु सम्यक् रीत्या संस्कृतिसंरक्षणं च कुर्वन्तः सन्ति। अत्र प्रतिसप्ताहं साप्ताहिक अभ्यासकक्ष्या भवति। IIT बाम्बे भारतीय प्रौद्योगिकी संस्थानं मुम्बैतः तत्र संस्कृताध्ययनकेन्द्रमस्ति। ततः एव सर्वम् अत्र
पाठनं सर्वं भवति। अत्र तु 22 छात्राः एतस्मात् मन्दिरात् परीक्षां लिखित्वा केन्द्रीयसंस्कृतविश्वविद्यालयस्य दीक्षापरीक्षा कृते परीक्षां लिखित्वा उत्तीर्णः अपि अभवन्। एतादृशम् अत्र संस्कृतसंरक्षणस्य कृते अत्र अय्यप्पामन्दिरे विशेष व्यवस्था अस्ति। कार्याणि प्रचलन्ति, भक्ताः आगच्छन्ति। अद्य तु उत्सवप्रतीतिः एव। अत्र सर्वे आगत्य अत्र मन्दिरे विष्णुभगवतः तदनन्तरम् अय्यप्पभगवतः सर्वेषां दर्शनं कुर्वन्तः सन्ति। अतः अय्यप्पा विष्णुमन्दिरं पवयितः वदन् अस्मि। धन्यवादः।